ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। शुक्लांबरधरौ विष्णुं शशिवर्णं सदुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरः। गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधामदिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। अथ श्रीमन्नारायणीयम् षोडशं दशकम् नरनारायणावतारवर्णनं दक्ष दक्षयागवर्णनं च दक्षो विरिञ्च धनयोधमनोस्तनूजां लब्ध्वा प्रसूतिमिक षोडशचापकन्याः धर्मे त्रयोदश ददौ पितृशस्तुदां च स्वाहां हविर्भुजसती इरिचेतुदंशे मूर्तिर्हि धर्मगृहीणि सुषेव भवन्तं नारायणं नरसकं महितानुभावम् यज्जन्मनि प्रमुदिता कृतदूर्यघोषाः पुष्पोत्करान् प्रभवरुषुर्नुनुवुः सुरौघाः दैत्यं सगसरकवसं कवचैप्रीतं परितं सागस्त्रवस्त्रतपसरमाभिलव्यैः पर्याय निर्मित तपसमरौ भवन्तौ शिष्टैककङ्कडममुं नेहतां सलीलम् अन्वराच्छन्नुपदिशन्नभिमोक्षधर्मं त्वं प्रधृत्मान् बदरिकाश्रममध्यवासीः चक्रोदते शमतपोबलनिस्समात्मा दिव्याङ्गना परिवृतं प्रिजिगायमारम् कामो वसन्तमलयानिलबन्धुशाली कान्ताकटाक्षविसिगैर्विकसत् विलासैः विद्यन्मुहुर्मुहरकम्प मुदीष्य सत्त्वां पीतत्वयाद जगते मृदुहास बाजा पीत्यालमङ्गज वसन्त सुराङ्गनावह मन्मानसन्दुविह जुषुत्वमिरिप्रुवानक तौ विस्मयेन परितस्तु वदाम दैक्ष्यां प्रादर्शयस्व परिसागर कादराक्षीः सम्मोहनाय मिलिता मदनातयस्ते त्वत्तासिका परिमलै किल मोहमापुः दत्तां त्वया च जगृसुस्तृपयैव सर्वासि कर्वकमनीं पुनरुर्वसीं तां दृष्ट्वोर्वसीं तव कादञ्च निशम्य चक्रः पर्याकुलो जनिभवन्महिमावमर्शात् एवं प्रशान्तरमणीयत्रावतारात् त्वत्तोदिको वरद कृष्णधनुस्त्वमेव दक्षस्तुतातुरशिलालनयना रजेन्दः नाद्यादृतस्त्वयि च कष्टमचान्तिरासीत् योनिव्यरुत्त सवभवत्तनमेव सर्वं यज्ञे स वैरपिसुने स्वसुधाौ व्यमानीत् कृच्छेत्तमर्थितमकसदुकृत्तशीर्षः देवप्रसादिदहरा तत्लप्तजीवक तत्पूरितः
क्रतुवर पुनराभशान्तिं सत्वं प्रशान्तिकरभागि मरुत्पुरेश इति श्रीमन्नारायणीये नरनारायणावतारवर्णनं दक्षयागवर्णनं चेति षोडशं दशकं समाप्तं नारायणाखिल गुरु भगवन्नमस्ते नारायणाखिल गुरु भगवन्नमस्ते अथ सप्तदशमं दशकं दुर्वचरितवर्णनम् उद्दानपादनिर्बधोर्मनुनन्तनस्य जाया बभूव सुरुचिर्निधरामभीष्टा अन्या सुनिधिरिति पर्तुरणादृदासा त्वामेव नित्यमगदिश्चरणं कदाभूत् अङ्गेऽपि दुसुरुचिपुत्रकमुत्तमं तं दृष्ट्वा ध्रुवः सुनीति सुतोतिरोक्षन् आशिक्षिपे किल चिसुस्तुतरां सुरुच्या दुःसन्तचा खलु भवत् विमुखैरसूया त्वन्मोहितोऽपि दरिपश्यति तारवच्छे दूरं दुरुक्ति निगदः स गतो निजाम्भां सा विश्वकर्मगदि सुन्दराय सन्तराणय पुंसां त्वत्पादमेव शरणं शिववे शशंस आकर्ण्यसोऽपि भवदर्शननिश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षक सन्दृष्टनारत निवेदितमन्द्रमार्गग त्वामाराराध तपसा मधुकाननान्ते ताते विषण्ण हृदये नगरीं गतेन टीनारदेन परिसान्त्वितचिद्दवृद्धौ पालत्वदर्पितमणाक्रमवर्तितेन निन्ये कठोरतपसा किल पञ्चमासान् तावत् तपोबल निरुच्वसिते तिकन्ते देवार्तितस्त्वमुदयत् करुणार्द्रशेताः त्वत्रूपचित्रनीलिनमते पुरस्तात् आविर्बभूवित विपो गरुडाधिरूढः त्वद्दर्शन परमद पारतरङ्कितं तं दृक्प्यां निमग्नमिव रूपरसायनेते दुष्टूषमाणमवगम्य कपोलदेशे सम्पृष्टवानसि तरणे तदादरेण तावत् विबोध विमलं प्रणुवन्तमेनम् आपाशास्त्वमवगम्य ततीयभावम् राज्यं शिरं समनुभूय भजस्व भूयक सर्वे तरन् ध्रुवपदं निवृद्धिहीनम् इत्युषित्वयि गते निरुपनन्दनोऽसौ आनन्दिता किल जनो नगरीमुपेतः रेमे चिरं भवदनुग्रहपूर्णकामः तादे गते च वनमातृत राज्यभारः यक्षेण देवनिगते पुनरुत्तमेऽस्मिन् यक्षैष युक्तनिरदो विरदो मनुक्त्या शान्त्या प्रसन्न हृदया धनदादुभेदात् त्वद्भक्तिमेव सुदृढामववृणोन् महात्मा अन्धे भवत्पुरुषनीतविमानयातक मात्र समं ध्रुवपते मुदितोऽयमास्ते एवं स्वकृत्य जनभः पालनलोलधीस्त्वं वातालयातिबनिरुन्धि ममाम यौघान् नारायणाखिल इति श्रीमन्नारायणीये दुर्वचरितवर्णनं नाम सप्तदशं दशकं समाप्तं नारायणाखिल गुरु भगवन्नमस्ते नारायणाखिल गुरु भगवन्नमस्ते अथ अष्टादशं दशकम् विरुतचरितवर्णनम्
जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्यौ व्यजनिसुतः सवेन नामा तत्तोषिदितमदिः स राजवर्यक त्वत्पादे निगिदमनावणङ्गदोभूत् पापोऽपि क्षितितलपला पालनाय वेनक पौर्यात्यैरुपनिहितः कठोरवीर्यक सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजान्ययन् न्यरौत्सीत् साम्प्राप्ते हि कथनाय तापसौखे मद्दोन्ये भुवनपदिर्न गच्छनेति द्वन्निन्दा वचन परो मुनीश्वरैतैः शाभाग्नौ शलपदशामनायिवेनक तन्नाशात् खलजनपीयुरुगै मुनीन्द्रैः तन्मात्रा शिरपरिरक्षिते तदङ्गे त्यक्तागे परिमतितादधोरुदण्डात् तोर्दण्डे परिमदिते त्वमाविरासीः विख्यातपृथुरुदितापसोपतिष्ठैः सूदाद्यै परिणुत भाविपूर्य वीर्यक वेनार्त्या कबलित सम्पदं दरिद्री आक्रान्तां निजधनुषा समाम काशीगि भूयस्तां निजकुलमुख्यवत्सयुक्तैः देवाद्यै समुचितचारुभाजनेषु अन्नादीन्यपिलषितानि यानि धानि स्वचन्तं सुरभिनुधनु मधूद् अस्त्वम् आत्मानैकचति मकैत्वयि धृतामन् आरब्धे शतमथ वाचि मेतयाके स्पर्तालुच्छतमकयेत्य नीचवेषः कृद्वाचन् तव तनयात् पराजितोऽभूत् देवेन्द्रं मुखरिति वाजिनं हरन्तं वह्नौ तं मुनिवरमण्डले सुगुषौ जुगुषौ रुद्धाने कमलभवेव क्रोधो समाप्तौ साक्षात् त्वं मधुरिपुमैक्षता स्वयं स्वं दत्तत्वौ तत्तत्त्वौ वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपदकथाभिदेव सत्रस्तं मुनिनिवहं हितानि शंसन् जग्जिष्टा सनकमुगान् मुनीन् पुरस्ताद् विज्ञानं सनकमुखोति तन्ततानक स्वात्मानं स्वयमकोमो वनान्तसेवी तद्दादृक्पृथुवपुरीश सत्वरं मे रोगौघं प्रशमय वादकेकवासिन् इति श्रीमन्नारायणीये पृथुचरितवर्णनं नाम अष्टादशं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ एकोनविंशं दशकम् प्राचेदशदकथानुवर्णनम् पृतोस्तु नप्ता पृथुधर्म कर्मटक प्राचीनबर्हिर्युवदौ शत्रुतौ प्रच्छेदसो नाम शुच्चेतससुतान् अजीजनत्वत्करुणाकुरानिव पितुः निरतस्य शासनात् भवत्तपस्या प्रतात् दशाभिते पयोनिधिं पश्चिममेत्य तत्तडे सरोवरं सन्ददृशुर्मनोहरम् तदा भवत्तीर्थमिदं समागतः भवो भवत्सेवकदर्शनादृतः प्रकाशमासत्
प्रकाशमासात्य प्रचेदसाम् उभातिषद्भक्ततमस्तव स्तवम् सत्स्तवं जपन्तस्तममी जलान्तरे भवन्तमासो विशतायुतं समाः भवत्सुखास्वाधरसादमीष्व्यान् बभूव कालो धृतवन्न शीघ्रदा तपोभिरेषा मदिमात्रवार्तिभिः स यज्ञहिंसा निरतोऽपि पावितः पीतोऽपि देशां कृकयादनारद प्रदर्शितात्मा भवदात्मताय ययौ कृपाफलेनैव प्रचेदसां प्रकाशमाकापदकेन्द्रवाहनः विराजिश्चक्रादिवरायुतां क्षुभिः भुजाभिरष्टाभिरुदञ्जिदत्युत्तुदिः प्रसेदसां तावदयाशतामपि त्वमेव कारुण्यपरात् वरानदाः बद्विचिन्ताभि शिवाय देहिनां भवत्वसौ रुद्रनुदिच्च कामधा आवाप्य कान्तां तनयामकीरुहां तया रमत्वं दशलक्षवत्सरी सुदोऽस्तु दक्षो ननु दत्तनाक्षमा प्रयासपेदिन्ययकतो मुदैव ताम् तदच्चते भूदलरोतिनस्तरून् कृतादकन्तो दुर्गिनेन वारिताः द्रुमै च दत्तान् तनयामवाप्यतां त्वदुःखकालं सुखिनोभिरेमिरे अवाप्य दक्षं स सुदं कृतात्वराः प्रचेदसो नारदलब्धयात्या अवाप पुराणन्तपदं तदाविदः वाताल त्वमीश वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये परिच्छेदसकथानुवर्णनं नाम एकोनविंशं दशकं शताब्दम् नारायणाखिल गुरु भगवन्नमस्ते नारायणाखिल गुरु भगवन्नमस्ते अथ विंशमं दशकम् विंशतितमं दशकं ऋषभयोगीश्वरचरितवर्णनम् प्रियवरदस्य प्रियपुत्रभूतात् आग्नेत्रा राजदुदितो हिनाभिः त्वां दृष्टवान् इष्टतमिष्टिमध्ये तदैव तुष्टै कृतयज्ञकर्मा अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञस्वतुल्यं सुधमर्त्यमानः स्वयं जनिष्येऽहमिति ब्रुवानः तिरोददा पर्यषि विश्वमूर्ते नाभिप्रियाया मतमेरुतेव्यां त्वमं शतो वृषपाभितानक अलोकसामान्य गुणप्रभावक प्रभावितो शेष जनप्रमोदः त्वयि त्रिलोकी प्रदिराज्यभारं नितायनाभिः सकमेरुतेव्या तपोवनं प्राप्य भवन्निषेवी कदखिलानन्दपदं पदन्ते यन्त्रस्त्वदुर्गर्षकृतादमर्षात् ववर्षणास्मिन्न जना बवर्षे यथा तथा त्वं निजयोगशक्त्या स्ववर्षमेण व्यददा सुवर्षं जितेन्द्रे तत्ताङ्गमणिं जयन्तीम् अदोद्वहन्नात्मरदाशयोऽपि अजीजनतत्र चदन्तनूजान् येषां क्षितीशो
भरतोऽग्रजन्मा न वा भवन् योगिवराण्यवान्ये त्वपालयन् भारतवर्षघण्टान् सैका त्वशीदस्तव शेषपुत्राः तवो बलाद् भूसुरभूयमीयुः उक्त्वा सुदेप्योद मुनीन्द्रमध्ये विरक्तिभक्त्यन्विदमुक्तिमार्गम् स्वयं गद पारम अंस्य वृद्धिं अधो जडोन्मत्तपिशाचर्यां परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्य मानक विकारहीनो विचचार कृष्णा महीमहीनात्मरसाभिलीनक तयुव्रतङ्को मृगगागचर्याम् चिरञ्चरन्नाभ्यपरं स्वरूपम् तवा हृदाङ्गकुटकाशले त्वं तापान्ममापावो वातनाथ इति श्रीमन्नारायणीये ऋषभयोगीश्वरचरितवर्णनं नाम मम विंशतितमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अत एकविंशतितमं दशकं द्विदीबादीषु भगवत्उपासन प्रकारवर्णनम् मध्योद्भवे भुव इलावृतनाम्नि वर्षे गौरी प्रधानवनिता जनमात्रभाजी शर्वेण मन्द्रनुदिभिः समुपास्यमानं सङ्कर्षणात्मकमतीश्वर संश्रये त्वाम् भद्राचवनामक इलावृतपूर्ववर्षे ऋषिभिः परिणूयमानं कल्पान्तकूटनिगमोद्धरणप्रवीणं ध्यायामि देव अयशीष धनुं भवन्तम् ध्यायामि दक्षिणकदे हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिवेशमानम् उद्दुङ्गशान्त धवलाकृतिमेघसुन्दं ज्ञानप्रदन्नरहरिं भगवन् भवन्तम् वर्षे प्रदिशि ललितात्मनि केतुमाले माले लीला विशेष ललितिं सिमितशोभनाङ्गं लक्ष्म्या प्रजापति च्युतैश्च निषेव्यमानं तस्या प्रियाय धृतकाम धनुं भजे त्वं रम्ये युधीचि खलु रम्यकनाम्नि वर्षे तत्वर्षनाथमनुवर्य सपार्यमाणं भक्तैरवत्सलममस्त्र मत्स्याकृतिं भुवननाद भजे भवन्तम् वर्षं हिरण्मय समाग्वय मौन्तराहम् आदीनमद्रिधृति कर्मडकामडाङ्गम् संसेवदे पितृगणप्रवरोर्यमायं तन्त्वां भजामि भगवन् परिषिन्मयात्मन् किञ्चोत्तरेषु कुरुषु प्रियाया धरण्या संसेवितो महितमन्त्रमुदिप्रभेदैः दंष्ट्राकाकृष्टकनपृष्ठगरिष्ठवर्ष्मा त्वं पाहि विघ्नुमुदयज्ञवरागमूर्ते यां यां दिशं भजति किं पुरुषाक्षवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमात्मुतरूपशाली रामात्मक परिलसन् परिभागि विष्णु श्रीनारदेन सग भारतकण्ठमुख्यैः
त्वं साङ्ख्ययोगनुदिभिः समुपास्यमानः आकल्पकालमिग साधुजनाभिरक्षी नारायणो नरसखः परिभाहि भूमन् प्लाक्षेर्करूपमयि साल्मयिन्तुरूपं द्वीपे भजन्ति कुच्च नामनि मन्निरूपम् क्रौञ्चेऽम्बरूपमत वायुमयं च शाखे त्वां ब्रह्मरूपमयि पुष्करनाम्नि लोकाः सर्वैर्ध्रुवादिपिरुडु प्रकरैः पुच्चादिकेष्ववयवेष्वभि कल्प्यमानैः त्वं शिंशुमारवपुषा मकतामुपास्यक सन्त्यासुरुन्दिनक नरकं मम सिन्धुशायिन् पातालमूलभुविशेषधनुं भवन्तं लोलैककुण्डलविराजिसहस्रशीर्षं नीलाम्बरं धृतहलम्बुजकाङ्कणाभिः जुष्टं भजेहरस्गतान् कुरुखेहनाथ नारायणाखिल गुरो इति श्रीमन्नारायणीये जम्बुद्दीपोदिषु भगवत् उपासना प्रकार वर्णनं नाग ये नाम एकविंशतितमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ द्वाविंशतितमं दशकम् अजोमिलो भाग्यानम् अजामिलो नाम मगीसुरपुरा शरण्विवो धर्मपदान् गृहाश्रमी कुरोर्गिरा काननमेद्य दृष्टवान् सुदृष्टचीलाङ्कुलटां मताकुलाम् स्वदप्रान्तोऽपि दहाहृदाशयक स्वधर्ममुद्सृज्य तया समारमन् अधर्मकारी दशमो भवन् पुनः तदौ भवन्नामयुते सुते समृद्ध काले यमराज किङ्करान् भयङ्करां स्त्रीन् अभिलक्षयन् भिया पुरामणाग्धस्मृतिवासना बलात् जुहाव नारायण नामकं सुतं दुराशयस्यापि तदा ध्वनिर्गद्वदीयनामाक्षर मात्रवैभवात् पुरोबिभे दुर्भवदीय पार्षदाः तदुर्भुजापि चपडा मनोरमाः अमुचञ्च सम्भाष्य विकर्षतो पठान् विमुञ्च देद्या रुदुदुर्बलाधमी निवारिदाद्देश भवच्चनैस्तथा तदीयपावन्निखिलन्यवेदयन् भवन्तु पापानि कथं तु निष्कृते कृते विभो दण्डनमस्ति पण्डिताः न निष्कृति विदिता भवादृशाम् इति प्रभो त्वत्पुरुषा बभाषिरे श्रुतिः समृद्धिभ्या विहिता व्रतादयः पुनन्ति पापन्नलुनन्ति वासना अनन्तसेवाद् निगृन्तदि त्वयीयम् इति प्रभो त्वत्पुरुषा बभाषिरे अनेन भोजन्म सहस्रकोटिभिः कृतेषु पापेष्व विनिष्कृति कृता यदग्रहीन्नाम पया कुले हरेः इति प्रभो त्वत्पुरुषा बभाषिरे निर्नाम बुद्ध्याभि मुकुन्द कीर्तनं दगत्य गौहान् महिमास्य दादृशः यदाग्निरेदांसि यदौषतं गतान् इति प्रभो तवत्पुरुषा बभाषिरे इति हृदैर्याम्य पडैरपाश्रुते भवत्पडानां चकने दिरोहिते भवत्समृतिं
कच्चन कालमाचरन् भवत्पदं प्रापि भवत्पदैरसौ स्वकिङ्करा वेदनशङ्कितो यमः त्वदङ्गरिभक्तेषु न गम्यतामिति स्वकीयभृद्यान् शिक्षु तुच्छकैः सतेव वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये अजोमुलो भाग्यानं नाम द्वाविंशतितमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते, नारायणाखिल गुरो भगवन्नमस्ते। अथ त्रयोविंशतितमं दशकम् चित्रकेतु उपाख्यानम् सरि दक्षचरितं चित्रकेतु उपाख्यानं च प्रचेदसस्तु भगवन्नपरो हि दक्षक त्वस्सेवनौ विदितसर्गविवृत्तिकामकः आविर्बभूविद तदा लसदष्टबाहुः तस्मै वरं तदितचां च वत्तूमसिग्नीम् तस्यात्मजाद्वयुतमीश पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमाबुः नैकत्र वासं ऋषये समुमोष चापं भक्तोत्तमध्वऋषिरनुग्रहमेव मेने षट् शशट्या ततो दुगिदिरुभिः सुगुरुजत्कुलौघान् दौवित्रसूनुरततस्य स विश्वरूपः दत्सोत्रवर्मित मचापयदिन्द्रमाझौ देवत्वदीय महिमा खलु सर्वजैत्रः प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राकृही निरुपदिरङ्गिरसप्रभावा लप्त्वैकपुत्रमद तत्र हदे सबन्ती शङ्कैरमुग्य तव चस्तव माययासौ तं नारतस्तु सममङ्गिरसतयालुः सम्प्राप्य तावदुपदर्श्य सुदस्य जीवम् कस्यास्मि पुत्र इति तस्य गिरा विमोहम् त्यक्त्वा त्वदर्शनवितौ निरुपदिन् नियुङ्कतः स्तोत्रं च मन्त्रमपि नारदतोदलप्त्वा तोषाय शेव बभुषो ननु ते तपस्यन् विद्यातरादिपदितां सखिल सप्तराद्रे लप्त्वाप्यकुण्डमदिरन्व भजद्भवन्तम् तस्मै मृणालनतवलेन सहस्रशीर्ष्णा रूपेण भक्तनुदिसिन्धगणावृतेन प्रातुर्भवन्न चिरतो नुदिभिः प्रसन्नक तत्त्वात्मतत्त्वमनुगृह्य धिरोदधात त्वद्भक्तमौलिरतसोऽपि स लक्षलक्षं वर्षाणि अर्षुलमना भुवनेषु कामं शङ्कापयन् गुणगणं तव सुन्दरीभिः सङ्गादिरेकरहितो ललितं चचार अद्यन्त शङ्क विलयाय भवत्प्रणुन्नक नूनं स्वरूप्य गिरिमाप्य महत् समाजे निःशङ्गमङ्गकृतवल्लभ मङ्गजारिं तं शक्करन् परिहसन्नुभयाभि चेपे निःसम्भ्रमस्त्वयमयाचित चापमोक्षक वृद्रासुरध्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनै समरे विचित्रं चत्रोरभिब्रह्मभाष्य कथः पतन्ते तत्सेवनेन दिदिरिन्द्रिव वदोत्यतापि तान् प्रत्युदेन्द्र सुकृतो मरुतोऽपि लेपे दुष्टासयोऽपि चुपदैव भवन्निषेवा दद्दादृशस्त्वमम मां पवनालयेश इति
श्रीमन्नारायणीये दक्षशरितं चित्रकेतुभाग्यानं चेति त्रयोविंशतितमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते।